ॐ उद्यद्भानुसहस्रकान्तिमरुणसौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जैर्दधतीं त्रिनेत्रविलसद् वक्त्रारविन्दश्रियम् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानीश्चशुरः कोपात् ययोयोद्धुत्थाम्बिका स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जगानतुरगान् बाणैः यन्तारं चैव वाजिनाम् चिच्छेद च धनुः सद्यो ध्वजं चातिसमुच्छ्रितम् विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथि अभ्यदावततां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान् तस्या खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राहशोलं सा कोपाद्दरुणलोचन शिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधा तेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगाम गजारूढः चामरस्त्रिदशार्धन सोऽपि शक्तिं मुमोचार्थ देव्यास्तामम्बिका द्रुतम् हुङ्काराभिहतां भूमौ पातयामास निष्प्रभाम् भग्नां शक्तिं निपतिताम् दृष्ट्वा क्रोधसमन्विता शिक्षेप चामरशूलं बाणैस्तदपि साक्षिणा ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थिता बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौतो तस्मान्नागान् महीं गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् क्रमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरः चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या
शिलावृक्षादिभिर्हत दन्तमुष्टिस्थलैश्चैव करालश्च निपातिता देवी क्रुद्धा गदा पातैः चूर्णयामास चोद्धतम् वाष्कलं बिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासिना कायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं सञ्चीयमाणेतो स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास ताङ्गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विधारितान् वेगेन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकम् अभ्यधावत सोऽसुरः सिंहं हन्तुमादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चान् चिक्षेपचननाद च वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत लाङ्गूलेनाहतश्चाब्धिः प्लावयामास सर्वतः धृतशृङ्गविभिन्नाश्च खण्डं खण्डं युयुर्घनाः श्वासानिलास्ता शतशो निपेतुर्नभसोऽचलाः इति क्रोधसमाद्मातम् आपतन्तं महासुरम् दृष्ट्वा सा चण्डिका कोपम् तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वै पाशम् तं बबन्धमासुरम् त्यत्याज माहिषं रूपम् सोऽपि बद्धो महामृधे ततः सिंहोऽभवत् सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवाशु पुरुषम् देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धम् ततः सोऽभून्महागजः करेण च महासिंहम् तं च कर्षजगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव शोभयामास त्रैलोक्यं सचराचरम् ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमम् पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन
चूर्णयन्तीं शरोत्करैः उवाच तं मदोद्धूत मुखरागाकुलाक्षरम् देव्युवाच गर्ज गर्ज शणं मूढ मधु यावत् पिबाम्यहम् मया त्वयि हते त्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तः तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासेना देव्या शिरश्छित्त्वा निपातितः ततो कृतं सर्वं दैत्यसैन्यं ननाशत प्रहर्षं च परं जग्मो सकला देवतागणाः तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः ओमिति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम 3. अध्यायः।